मित्रस्यं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि तदं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः हरिः ॐ अरविस्नपरम् हरिः ॐ दधिक्रावण्णो अकारिणं विष्णोरस्वस्य वादिनः सुरभिनो मुखाकर्पणायो हि कारिणो दधिक्रावण्णो अकारिणं विष्णोरस्वस्य वादिनः सुरभिनो मुखाकर्पणायो हि दारिषतो हरिः ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टुवांसस्तनूभिः व्यसेम देवहितं चिरायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न मित्रस्यं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि तदं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः हरिः ॐ अरविस्नपरम् हरिः ॐ दधिक्रावण्णो अकारिणं विष्णोरस्वस्य वादिनः सुरभिनो मुखाकर्पणायो हि कारिणो दधिक्रावण्णो अकारिणं विष्णोरस्वस्य वादिनः सुरभिनो मुखाकर्पणायो हि दारिषतो हरिः ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः